જય શ્રી સ્વામિનારાયણ। આવો સૌ સાથે મળી ઘરે બેઠા લાભાન્વિત થઈએ। આપણ સર્વેને ભગવાન શ્રી હરિમાં પ્રીતિ થાય, તેમના સ્વરૂપની દ્રઢતા થાય, આપણું જીવન ધર્મ જ્ઞાન વૈરાગ્ય ભક્તિથી સભર બને અને ભગવાન શ્રી હરિની પ્રસન્નતાના પાત્ર બનીએ। તીર્થધામ સરદારને આંગણે ઉજવાયેલ પવિત્ર અધિક માસમાં શ્રી હરિવાક્ય સુધા સિંધુ હોમાત્મક યજ્ઞ અનુષ્ઠાન પૂજ્ય સદ્ગુરુ સ્વામી શ્રી નિત્ય સ્વરૂપદાસજીના પાવન સાનિધ્યમાં વિદ્વાન સંતો દ્વારા સંસ્કૃત શ્લોક ગાન સાથે શાસ્ત્રોક્ત વેદોક્ત વિધિ સહ યોજાયેલ આપણે ઘરે બેઠા પુષ્પ અક્ષત વડે આહુતિ આપી। हरि ओम सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् सभूमिकौ सर्वस्य प्रतिष्ठदशाङ्कुलम् पुरुष एवेदकौ सर्वं यद्भूतं जश्च भाव्यम् उतामृतत्वशेषानो जतन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदेत् पुरुषः पादोऽस्येहा भवत् पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिष्टत पश्चात् भूमिमतो पुरः तस्माद्धज्ञात् सर्वभूतः संभृतं पृखदाज्यम् पशुस्ताश्चक्रे वायव्या नारण्य ग्राम्याश्च ये तस्माद्धज्ञात् सर्वभूतरिचः समानि जग्नीरे छन्दागुषि जग्नीरे तस्माद्यजुस्तस्मादजायत तस्मादश्व अजायन्त जे केचोभयादतः गावो हा जग्नीरे तस्मात् अजावयः तं जग्नं वरैखिप् रुक्षन् पुरुखं जातमग्रतः तेन देव अयजन्त साध्यारिखयश्च ये यत्पुरुखं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्यासित् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यां गुं शूद्रो अजायत चन्द्रमा मनसो जास्तश्चक्षोः सूर्य अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षकौशीष्णोर्द्योः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देव यज्ञमतन्वत वसन्तोऽस्यासीद्दाज्यं ग्रीक्म इद्मः शरद्धविः सप्तास्यासन् मया कृष्णेन निहताः सार्जुनेन रणेषु ये प्रवर्तयिष्यन्त्यसुरा स्ते त्वधर्मं यदाक्षितो धर्मदेव तदा भक्ताद् अहं नारायणो मुनिः
जनिषे कौशले देशे भूमो हि सामगो द्विजः मुनिशापानृतां प्राप्ता दृशिंस्तात तथोद्धवम् ततो वीतासुरेभ्योऽहं सद्धर्मं स्थापयन्नज सद्धर्मं स्थापयन्नज। बोलो स्वामीनारायण भगवाननी श्री हरि कृष्ण महाराजनी श्री राधा रमण देवनी श्री लक्ष्मी नारायण देवनी जय श्री नर नारायण देवनी श्री गोपीनाथ जी महाराजनी श्री मदन मोहन जी महाराजनी श्री काष्ठभंजन देवनी जय। कांश्चित् श्रीकृष्ण रूपं च गोलोकेक्षरधामनि लक्ष्मीराधाद्युपेतं स्वं दर्शयामास स प्रभुः स्वामिनारायणाय स्वाहा। वैकुण्ठे विष्णुरूपं स्वं लक्ष्मीनन्दादिसेवितं कांश्चित् प्रदर्शयामास समाधो नृंस ईश्वरः स्वामिनारायणाय स्वाहा। निरन्नमुक्तोपेतं स्वं महापुरुषरूपिणं श्वेतद्वीपे मृते कांश्चित् समाधावदिदृशत् स्वामिनारायणाय स्वाहा। कांश्चिदव्याकृते युक्तं लक्ष्मीकीर्त्यादिशक्तिभिः स्थितं स्वं भूमरूपेण दर्शयामास मानवान् स्वामिनारायणाय स्वाहा। नारायणर्षिरूपेण संस्थितं बदरीवने नरादियुक्तं स्वं कांश्चित् समाधो नृण दर्शयत् स्वामिनारायणाय स्वाहा। योगेश्वरस्वरूपेण स्थितं स्वं क्षीरवारिधौ लक्ष्म्यादियुक्तं कांश्चिच्च दर्शयच्छेषसायिनं स्वामिनारायणाय स्वाहा। हिरण्यमयाख्य पुरुषरूपेणादित्यमण्डले संस्थितं स्वं नरान् कांश्चित् समाधौ समदर्शयत् स्वामिनारायणाय स्वाहा। कांश्चिच्च यज्ञपुरुषरूपेणाग्नेयमण्डले संस्थितं स्वं स भगवान् दर्शयामास मानवान् स्वामिनारायणाय स्वाहा। अवस्थात्रितयातीतं सच्चिदानन्दलक्षणं द्रष्टाख्यं ब्रह्मरूपं स्वम् ऐक्षयत्कांश्चन प्रभुः स्वामिनारायणाय स्वाहा। कांश्चिद्वैराजरूपेण स्थितं स स्वमदर्शयत् कांश्चिच्च दर्शयामास द्वीपखण्डाधिदेवताः स्वामिनारायणाय स्वाहा। षट्चक्रदेवतः कांश्चित् क्रमेणादर्शयत् स च क्वचित् दूरस्थभक्तेभ्यः प्रादात् साक्षात् स्वदर्शनं स्वामिनारायणाय स्वाहा। क्वचित् दूरस्थभक्तैः स्वे गृहे स्वप्रतिमान्तिके बुभुजे घृतनैवेद्यम् आश्चर्यं जनयन् स च स्वामिनारायणाय स्वाहा। अन्तकाले क्वचिद् भक्तान् नीनीशूर्धाम चात्मनः तद्ग्राममेत्य साक्षात् स्वम् ऐक्षयत् स निजान् स्वामिनारायणाय स्वाहा। अलौकिकैश्वर्यमित्थं दर्शयन्तं जनान् हरिं सहस्रशो जना दृष्ट्वा साश्चर्यं विविदुः प्रभुं स्वामिनारायणाय स्वाहा। स्वं स्वं मतं स्वगुरुन् हित्वा ते दृढनिश्चयः तमेव भेजुः प्रत्यक्षं दीक्षाग्रहणपूर्वकं स्वामिनारायणाय स्वाहा। वादेन जेतुं संहत्य बहवो मतवादिनः न शेकुस्तं तदा नत्वा प्रोचुः प्राञ्जलयोऽखिलाः स्वामिनारायणाय स्वाहा। त्वमेवैकोऽसि भगवान् इति विद्मोद्य निश्चितं दिदृक्षामः स्वेष्टदेवान् कृपया तान् प्रदर्शय स्वामिनारायणाय स्वाहा। अथ तत्कृपया सद्यः समाधिं प्राप्यते हृदि स्वस्वेष्टदेवान् ददृशुः स्वस्वशास्त्रश्रुतान् पृथक् स्वामिनारायणाय स्वाहा। वल्लभीयास्तथा माध्वान्नेम्बादित्याष्टवैष्णवः तं बालकृष्णं ददृशुर्वृन्दावनविहारिणं स्वामिनारायणाय स्वाहा। रामानुजास्तु ददृशुः श्रीमन्नारायणं च तं रामभक्ता रामरूपं ब्रह्मज्योतिश्च शाङ्कराः स्वामिनारायणाय स्वाहा। शेवाश्च पार्वतीकान्तं सौरास्तं च हिरण्मयं देवीरूपं तथा शाक्ता गणपत्या गणाधिपं स्वामिनारायणाय स्वाहा।
पिङ्गाम्बरं च यवनाजैनास्तीर्थङ्करं च तं ददृशुर्व्युत्थितास्तेऽथ तं जग्युः सर्वकारणं स्वामिनारायणाय स्वाहा ततस्तदाश्रयं कृत्वा भेजुः प्रत्यक्षमेव तम् एवं प्रताप एकान्त धर्मं संस्थापयत् क्षितौ स्वामिनारायणाय स्वाहा आढ्यैः स्वभक्तेर्गृहिभिः सोन्नसत्राण्यचीकरत् विष्णुयागमहारुद्रातिरुद्रांश्च यथाविधि स्वामिनारायणाय स्वाहा अतितृपच्च मिष्टान्निर्ब्राह्मणान् सहस्रशः दानानि दापयामास तत्र तत्र च भूरिशः स्वामिनारायणाय स्वाहा साधु ब्राह्मणदेवार्चा अहिंसाश्च मखान्मुहुः कारयामास चाधर्म पाखण्डोच्छेदनं भुवि स्वामिनारायणाय स्वाहा यत्र यत्र चरद्भूमौ तत्र तत्र स सर्ववित् स्वभक्तान् बोधयामास सत्शास्त्राणां रहोऽखिलं स्वामिनारायणाय स्वाहा धर्ममात्मपरज्ञानं वैराग्यं भक्तिमुत्तमां यथावत् कथयामास सभेदं च सविस्तरं स्वामिनारायणाय स्वाहा एवमानन्दयन् भक्तान् सोऽवसद्दुर्गपतने अभयक्ष्मेश तत्पुत्र भक्तिवश्यस्तदालये स्वामिनारायणाय स्वाहा जन्माष्टम्यन्नकूटादीन् वसंस्तत्र महोत्सवान् महद्भिरेव सम्भारैः सोऽनुवर्षमकारयत् स्वामिनारायणाय स्वाहा साधवो वर्णिनस्तत्र गृहिणो नेकदेशतः तद्दर्शनार्थमा जग्मुस्तेषु तेषु मुहुर्मुहुः स्वामिनारायणाय स्वाहा नानाविधां शुकाभूषा गन्धपुष्पसर्गादिभिः पुपूजुस्ते च भक्त्या तं यथाशक्ति यथोचितं स्वामिनारायणाय स्वाहा साधुन् सहस्रशतस्तत्र ब्राह्मणाश्चोत्सवेषु स भक्ष्यभोज्यैर्बहुविधैस्तर्पयामास सादरं स्वामिनारायणाय स्वाहा हरेस्तस्याङ्गचिह्नानि चेष्टा नैसर्गिकीस्तथा कथयामि समासेन तदीयध्यानसिद्धये स्वामिनारायणाय स्वाहा प्रभोरस्याङ्घ्रतलयोर्मध्यस्थशोणयोर्द्वयोः अविच्छिन्ने ऊर्ध्वरेखे जाते मूलाग्रयोर्द्विधा स्वामिनारायणाय स्वाहा दक्षपादतलेऽङ्गुष्ठ समीपेऽस्ति सुशोभनः मिलन्निवोर्ध्वरेखाया भागं चैवाग्रिमं यवः स्वामिनारायणाय स्वाहा तत्रैवोभयतश्चोर्ध्वरेखा मत्स्यब्जमङ्कुशं ध्वजाष्टकोणव्रज्राणि स्वस्तिकश्च सजाम्बवः स्वामिनारायणाय स्वाहा दक्षपादाङ्गुष्ठनखे रेखास्त्येका च पाटला अङ्गुष्ठस्य बहिर्भागे तिलको वर्तते स्य च स्वामिनारायणाय स्वाहा उपाङ्गुष्ठाङ्गुली वाम पार्श्वे तिलकस्तथा अन्त्याङ्गुलिर्बहिर्भागे तिलकश्च नखान्तिके स्वामिनारायणाय स्वाहा वामपादतले चोर्ध्वरेखाया वामभागतः अस्त्य संस्पृष्टमन्योन्यं श्यामबिन्दुद्वयं प्रभोः स्वामिनारायणाय स्वाहा तत्रैव च फणाभ्यासे वर्तते व्योमलक्षणं संस्पर्शम् ऊर्ध्वरेखायास्तच्च प्राप्नुवदीक्षते स्वामिनारायणाय स्वाहा अन्यान्यपि च लक्ष्माणि सन्ति तत्र धनुर्धटः मत्स्यस्त्रिकोणः सुरभिचरणश्चार्धचन्द्रकः स्वामिनारायणाय स्वाहा सर्वेऽपि नखरास्तस्य पादयोरुभयोरपि उत्तुङ्गाः शोणवर्णाश्च सन्ति तेजस्विनस्तथा स्वामिनारायणाय स्वाहा उपरिष्टादङ्गुलीनां दशानामपि पादयोः तनुरुहाणि सूक्ष्माणि भवन्त्येव मृदूनि च स्वामिनारायणाय स्वाहा अङ्गुष्ठ तत्समीपस्थाङ्गुल्योरुभयपादयोः पादुका कीलिघा दृष्टेश्चिह्नं भवति वर्तुलं स्वामिनारायणाय स्वाहा अष्टाङ्गयोगाभ्यसनं पुरा कृतवतः प्रभोः गुल्फयोस्तदधस्ताच्चासनद्घृष्टेश्च लक्ष्मणी स्वामिनारायणाय स्वाहा पञ्चाङ्गुलोर्ध्वगुल्फाश्च दक्षाङ्घ्रेस्तिलकोर्सितः कीर्णो वृक्षक्षतेरूरो बाह्यतो वर्ततेस्य च स्वामिनारायणाय स्वाहा पञ्चाङ्गुलोर्ध्वं वामाङ्घ्रेर्गुल्फाद् अस्ति तिलो महान्
जङ्घायां निकटे चास्य तिलः सूक्ष्मोऽपि वर्तते स्वामिनारायणाय स्वाहा अस्यैव चरणस्यापि जानुनोर्बहिरेककः पूर्वस्मात् कञ्चन न्यूनः कीर्णो भवति तद्विधः स्वामिनारायणाय स्वाहा परिधानीय वस्त्रस्य घर्षणाच्च कटिद्वये अस्ति रेखासितातिर्यग् उदरे च वलित्रयं स्वामिनारायणाय स्वाहा गम्भीरवृत्तनाभेश्च वलयाग्रेऽस्ति दक्षिणे तिलो वामे ततः किञ्चित् दूरे च भवति प्रभोः स्वामिनारायणाय स्वाहा दक्षिणेथ हरेः कुक्षौ भवत्येकस्तिलो महान् द्वितीयस्तु ततः किञ्चित् दृश्यतेऽल्पस्तदन्तिके स्वामिनारायणाय स्वाहा नाभेरुर्ध्वदयङ्गुलान्ते वर्तन्तेऽस्य तिलास्त्रयः वामे दक्षे च नलके तत्रेके कौन्तरा परा स्वामिनारायणाय स्वाहा तत्रयो मध्यमस्तस्माद् ऊर्ध्वतोऽद्यङ्गुलान्तरे वर्तते तिल एकश्च मिताहारत्वसूचकः स्वामिनारायणाय स्वाहा वामे तिलानां महतां कुक्षिकक्षान्तरालगा चतुर्णां पङ्क्तिरस्त्येका सूक्ष्माणां च तदन्तिके स्वामिनारायणाय स्वाहा आवर्तोरुदितस्यास्ति रोम्णां श्रीवत्ससंज्ञकः पञ्चाङ्गुलमूरो मध्य आरक्तार्धेन्दुलक्षणं स्वामिनारायणाय स्वाहा तन्मध्ये वामतः किंश्चित् भवत्येको महांस्तिलः ततो द्व्यङ्गुलदूरे च तिलोरन्त्यन्योऽपि वामतः स्वामिनारायणाय स्वाहा तस्मात् तिलाद्वयङ्गुलान्ते वामतोऽस्त्यपरस्तिलः लक्ष्मणी तप्तमुद्राया वर्तते च स्तनोपरि स्वामिनारायणाय स्वाहा चतुस्तिलोर्ध्वपङ्क्तिश्च दक्षबाह्वतिकेन्तरे त्र्यङ्गुलाधो बाहुमूलात् तप्तमुद्रा किणोऽस्ति च स्वामिनारायणाय स्वाहा तत्पार्श्वे बाह्यतः सूक्ष्मा वर्तते च ततुस्तिली अधस्तात् कूर्परस्योर्ध्वं मणिबन्धात्तिलद्वयी स्वामिनारायणाय स्वाहा स्वामिनारायणस्यास्य मूलतस्त्र्यङ्गुलान्तरे अधस्तात् तप्तमुद्राया लक्षणं स्पष्टमीक्षते स्वामिनारायणाय स्वाहा वामस्याथ भुजस्यास्य मूलतस्त्यङ्गुलान्तरे अधस्तात् तप्तमुद्राया लक्षणं स्पष्टमीक्षते स्वामिनारायणाय स्वाहा अधश्च कूर्पराधस्थोर्ध्वभागे वर्तते तिल तथैको विद्यते तस्य तर्जनी मध्यमान्तरे स्वामिनारायणाय स्वाहा अन्तर्भागे तिलः सूक्ष्मस्तर्जनी करजान्तिके करपृष्ठान्तराले च तिल एकोऽस्य वर्तते स्वामिनारायणाय स्वाहा रक्ततुङ्गाश्च तीक्ष्णाग्रा दोष्णोः सन्ति नखा हरेः ईशच्छ्यामसुरेखे च तले कोकनदोपमे स्वामिनारायणाय स्वाहा उभाभ्यां मणिबन्धाभ्याम् ऊर्ध्वमष्टाङ्गुलोत्तरे भवतस्तप्तमुद्राङ्कौ कूर्परौ चासितावुभौ स्वामिनारायणाय स्वाहा तिलो महान् अल्पकश्च जतृणोर्भवतोऽन्तरे अधस्तात्तस्य च हनोर्वर्तते तिल एककः स्वामिनारायणाय स्वाहा वामस्कन्धाद्व्यङ्गुलादः सरोमा पृष्ठतस्तिलः एकश्च तदधोन्यश्च वर्तते तदधस्तिलः स्वामिनारायणाय स्वाहा घाटाया रत्र्यङ्गुलाधस्ताद्वंशास्थो वामतिलः एकोऽथ दक्षिणांशस्य पश्चाद्भागोऽस्ति स्थौल्पकः स्वामिनारायणाय स्वाहा वंशास्थिमध्यतो दक्षभागे तिलचतुष्टयम् अस्त्यथो नासिका पार्श्वे दक्षेस्त्येकस्तिलो महान् स्वामिनारायणाय स्वाहा अस्माद् ऊर्ध्वं नेत्रकोणात् अधोस्त्येकस्तिलोल्पकः शीतलास्फोटसूक्ष्माङ्का नासिकोपरि सन्ति च स्वामिनारायणाय स्वाहा चक्षुषोरुभयोस्तस्य पक्ष्मणोरुभयोरपि पतत्युन्मीलने सूक्ष्मा वलयोधस्तथोपरि स्वामिनारायणाय स्वाहा मुखे दक्षिणतोघस्ताद् आद्यद्रष्ट्रान्तरे सितं लक्षणं वर्तते तस्य जिह्वाब्जदलसन्निभा स्वामिनारायणाय स्वाहा अन्तरे वामकर्णस्य बिन्दुर्भवति मेचकः भाले तस्योर्ध्वपुण्ड्राङ्क उत्तुङ्गवितते स्थित स्वामिनारायणाय स्वाहा भालस्य दक्षिणे भागे केशेभ्योऽधोऽस्ति लाञ्छनं दक्षश्रवणशष्कुल्याश्चाधोश्चेकस्तिलोल्पकः स्वामिनारायणाय स्वाहा तालुदेशे तिलोऽस्त्येक एकश्चास्ति शिखाग्रतः
तिलास्त्रयः शिखा पश्चात् दक्षभागेस्य सन्ति च स्वामिनारायणाय स्वाहा रूप सौंदर्य माधुर्य जुष्टा पुष्टातिशोभना मनोहरा घनश्यामा मूर्तिः शान्तास्य वर्तते स्वामिनारायणाय स्वाहा अस्ति दुर्गपुरे मूर्तिर्गोपीनाथस्य यावती उन्नतास्यापि मूर्तिश्च तावत्येवोन्नतास्ति हि स्वामिनारायणाय स्वाहा सामुद्रिकोक्तसल्लक्ष्मलक्षितावयवाकृतेः हरेरुक्तानि लक्ष्माणि वीक्षाण्येतानि चिन्तने स्वामिनारायणाय स्वाहा भक्तिधर्मात्मजस्यास्य हरेरथनिसर्गजाः चेष्टाविशेषः कथ्यन्ते हृदि तत्स्मृतिहेतवः स्वामिनारायणाय स्वाहा जितनिद्रः सोऽनुदीनम् उपान्त्ये क्षणदाक्षणे उत्थाय कुरुते दन्तधावनं चाप्लवं ततः स्वामिनारायणाय स्वाहा वासः प्रमार्जिताङ्गोर्ध्वम् आर्द्रस्नानां शुकस्य सह कृत्वोरुमध्ये निष्पीड्य ततो माष्ट्याङ्घ्रिजानु च स्वामिनारायणाय स्वाहा शीतवासो धृतिरुचिः शीतं सूक्ष्मं घनं शुचिः अंशुकं परिधत्ते सो कटिबन्धदृढं ततः स्वामिनारायणाय स्वाहा उत्तरीयां शुकं श्वेतं परिवीयाथ पादुके धृत्वा पद्भ्यां शुचिस्थानं गत्वा पीठे निषीदति स्वामिनारायणाय स्वाहा सन्ध्यादिकृष्णपूजान्तं वर्णीन्द्रः श्रीहरिस्ततः स्वीयं नित्यविधानं च यथा विध्यनुतिष्ठति स्वामिनारायणाय स्वाहा कर्णपृष्ठेन शुकं कृत्वा संव्यानं भोजनक्षणे वाममाकुञ्च चोत्तम्य दक्षपादं निषीदति स्वामिनारायणाय स्वाहा पूर्वास्य उत्तरास्यो वा हरिर्दक्षिणकूर्परं दक्षजानुपरि दधत् भुङ्क्ते मुहुरपः पिबन् स्वामिनारायणाय स्वाहा यं यं पदार्थं जानाति भुञ्जानः स्वादु सद्रसं तं तं निचेष्टभक्तेभ्यो दापयत्यादराद्भृशं स्वामिनारायणाय स्वाहा मीतभोजनशीलौ सौ समये भोजनस्य च उद्गारमाचरस्तुन्दे परिवर्तयते करं स्वामिनारायणाय स्वाहा कस्मैचित् कर्हिचित् प्रीतो निजभक्तजनाय च आत्मनो भोजनस्थालं दत्ते वादापयत्यसौ स्वामिनारायणाय स्वाहा वामस्कन्धे पटिं कृत्वा कट्यां चाबध्यतां दृढं परिवेशयति प्रीत्या साधून् भोज्यानि भूरिशः स्वामिनारायणाय स्वाहा आदने हरिभक्तानां चादृतः परिवेषणे श्राद्धः प्रीतो भक्ष्यसंज्ञा वदंश्चरति पङ्क्तिषु स्वामिनारायणाय स्वाहा वर्षासु वा शरत्काले स्नातुं भक्तजनैः सह उन्मत्गङ्गामच्छोदां याति दुर्गपुरान्तिके स्वामिनारायणाय स्वाहा प्रशंसंस्तन्नदीतोऽयं साकं तैः स्वाननेक्षणैः बहुधैव चलक्रीडां हर्षयन्स्तान् करोत्यसौ स्वामिनारायणाय स्वाहा दूर्द्वयाङ्गुलिसंरुद्धनासा नेत्रस्रवोऽन्तरः स निर्मज्जति नद्यादौ चिरं तत्र च वर्तते स्वामिनारायणाय स्वाहा जलाद् उन्मज्जति यदा तदा दक्षिणपाणिना परिमार्ज्य स्ववदनं गण्डुषान् कुरुते ततः स्वामिनारायणाय स्वाहा नद्यां तिष्ठन् गापयति कृष्णपद्यानि साधुभिः स्वयं च गापयन् सोत्साहं तालिका वादयन् क्वचित् स्वामिनारायणाय स्वाहा स्नात्वावलम्ब्य स्वप्रेष्ठभक्तपाणिं स्वपाणिना प्रहृष्टवदनैः साकं नद्या निःसरति स्वकैः स्वामिनारायणाय स्वाहा बध्नन् शीर्षपटं धत्ते तदग्रेणैव शेखरं तत्पेचकं च भ्रूकूटौ कृत्वा बध्नाति सौदृढं स्वामिनारायणाय स्वाहा आरुह्याश्ववरं नद्या वृतो भक्तैः सहस्रशः सुखयन् स्वेक्षकदृशः स्वावासं समुपैति सः स्वामिनारायणाय स्वाहा यदा चलत्यसौ तर्हि वामस्कन्धे सितां पटिं तिर्यग्विधाय कूरुते दक्षदोश्चालनं मुहुः स्वामिनारायणाय स्वाहा सनक्तकं दक्षपाणिं चालयंश्चलति क्वचित् निसर्गसत्वरगतिः सोऽनुद्रुतनरव्रजः स्वामिनारायणाय स्वाहा वामकुक्षौ वामपाणिं कृत्वान्यं च सनक्तकं चालयंश्चलति क्वापि चट् चट् ध्वनिपादुकः स्वामिनारायणाय स्वाहा क्वचित् कार्याय तिष्ठन् वा शनकैर्भवति व्रजन् मन्दं मन्दं ताडयति मुष्ट्योरुं दक्षिणं तदा स्वामिनारायणाय स्वाहा क्वचित्
तत्तु जनसम्मर्द उत्थिते रजशिक्षितेः दधाति मुखनासाग्रे नक्तकं स्वस्य पाणिना स्वामिनारायणाय स्वाहा। मंच निषीदति क्वापि स्वाच्छन्ने गुप्तदोरके चक्रके वापि मंचस्थे पार्श्विके दीर्घवर्तुले स्वामिनारायणाय स्वाहा। आस्ते विरासने नैव क्वापि क्वापि तु वाससा आबध्य जानुनी प्रायश्चोपश्चभ्येव पार्श्विकं स्वामिनारायणाय स्वाहा। निषीदत्यासने यत्र तत्रावष्टभ्य पार्श्विकं प्रसारितैकपादेन्यं निधत्तेऽङ्घ्रिं क्वचिच्च सह स्वामिनारायणाय स्वाहा। क्वचिन्निषणः संख्याग्रे ऊर्ध्वरेखोपरि प्रभु दक्षपाण्यङ्गुलीमूर्ध्वं शनेरावर्तयत्यसौ स्वामिनारायणाय स्वाहा। जिह्वैकभागं दन्ताग्रावष्टब्धं च विधाय सः प्रायो निषिदतीत्येषा तस्य साहजिकी क्रिया स्वामिनारायणाय स्वाहा। उपविष्टः कर्हिचिच्च मोटयन्नात्मकन्धरां गृहीत्वा चिबुकप्रान्तो कट्कारं वादयत्यसौ स्वामिनारायणाय स्वाहा। यदा क्वचित् स्वभक्तेन पृष्ठं संवाहयत्यसौ स्वस्य वक्षस्थले तर्हि पार्श्विकं निदधाति च स्वामिनारायणाय स्वाहा। आसीनो यत्र कुत्रापि तुलसी जपमालिकां दक्षदोर्मध्यमा मध्य पर्वण्यावर्तयत्यसौ स्वामिनारायणाय स्वाहा। द्विगुणीकृत्य तां वामे करे धृत्वान्यपाणिना क्रीडन्नीव क्वचिद्वौ द्वौ वा कर्षति च तन्मणि स्वामिनारायणाय स्वाहा। कृष्णवार्तारतः क्वापि मालां तां करमध्ययोः दधानः सङ्घलीकृत्य ताभ्यां घर्षत्यसौ मुहुः स्वामिनारायणाय स्वाहा। जपमाला क्वचित् स्वस्य पार्श्वे न स्याद् यदा तदा गणयत्यङ्गुलीनां च पर्वभिर्मनुमीशितुः स्वामिनारायणाय स्वाहा। निमील्य नेत्रकमले ध्यायन्नात्मानमात्मनि क्वचिद्दास्ते क्वचिच्चासौ उन्मीलितविलोचनः स्वामिनारायणाय स्वाहा। सवाद्यं सत्सु गायत्सु क्वचित् ध्यायन्निषीदति चमत्कृत्यैव जागर्ति क्वचिच्च ध्यानयोगतः स्वामिनारायणाय स्वाहा। क्वचित् सदसि भक्तानां मध्यस्थो वादयस्त्रुटिं कराभ्यां वा करेणापि साकं गायति तैरसौ स्वामिनारायणाय स्वाहा। तालिका वादयित्वोच्चैः क्वचित् गायत्सु सत्स्वसौ कृष्णपद्यानि तैः साकं तथा कुर्वन् सुगायति स्वामिनारायणाय स्वाहा। क्वचित् कृष्णकथां शृण्वन् स्वयं पौराणिकान्तिकं शनैः शनैरसाद्याति प्रजहन्निजमासनं स्वामिनारायणाय स्वाहा। सवादित्रं च भक्तेषु कीर्तयत्सु क्वचिद् हरिम् एवं तदन्तिकं याति वार्ता वातैः सहाचरन् स्वामिनारायणाय स्वाहा। शृण्वन् कथां भगवतो मुहुर्वक्ति हरे इति तद्रसाविष्टचित्तत्वात् तथान्यासु क्रियास्वपि स्वामिनारायणाय स्वाहा। क्रियान्तरं यदा चास्य याति स्मृतिपथं तदा विलोकयन् निजान् भक्तान् पुरःस्थान् स्मयते ह्यसौ स्वामिनारायणाय स्वाहा। वार्ता कुर्वन् क्वचित् तत्प्रीत्या शृण्वन् वापि हरेः कथां गापयन्स्तं च वा क्वापि किंश्चिद्वान्तर्विचारयन् स्वामिनारायणाय स्वाहा। स्वस्थ आस्ते यदा तर्हि भोक्तुं पृच्छे च वार्चितुं पुष्पाद्यैर्यो मुमागच्छेत् तस्मै क्रुध्यत्यसौ भृशं स्वामिनारायणाय स्वाहा। क्वचित् सदसि भक्तानां निषण्णः पीठ उत्तमे धर्मज्ञानविरागाढ्यां भक्तिं तान् बोधयत्यसौ स्वामिनारायणाय स्वाहा। तेषामेवाग्रतः क्वापि रहस्यं साङ्ख्ययोगयोः पञ्चरात्रस्य च ब्रूते वेदान्तस्य क्वचित् स्फुटं स्वामिनारायणाय स्वाहा। धर्मादिवार्तां सदसि यदा शौच चिकीर्षति तदा स्वामौनयत्पादौ ऊर्ध्वदोस्तालिवादनैः स्वामिनारायणाय स्वाहा। यदा महासभायां तु वार्तामेष चिकीर्षति तदा तुत्थाय पीठात् स्वान् मौनयत्येवमेव हि स्वामिनारायणाय स्वाहा। कुर्वन् धर्मादिवार्तां च तदेकाग्रमनस्तया उत्तरीयमधस्रंसन् नानुसन्धत् आत्मनः स्वामिनारायणाय स्वाहा। क्वचित् सभोपविष्टोऽसौ आत्मभक्तान् परस्परं प्रश्नोत्तराणि बहुधा कारयत्यात्मनः पुरः स्वामिनारायणाय स्वाहा। तत्रापि केनचित् प्रश्ने पृष्टे निर्दुष्करोत्तरे
करोत्यानन्दयन् सर्वान् स्वयमेव तदुत्तरं स्वामिनारायणाय स्वाहा कृष्णवार्तां क्वचित् कुर्वन् पुष्पगुच्छं पुरोगतं कुसुमं वा महादोर्भ्यां विमर्दयति संसदि स्वामिनारायणाय स्वाहा वार्तां कुर्वन् क्वचित् साकं निजभक्तिः पुरः स्थितिः स्वनक्तकस्यैकदेशं धृत्वा गुणयति यसौ स्वामिनारायणाय स्वाहा नानादेश अगतैः स्वीयभक्तैः प्रीत्या कृतां क्वचित् उत्सवाहेषु महतीं पूजाम् अङ्गीकरोत्यसौ स्वामिनारायणाय स्वाहा क्वचित् भक्तिः अर्प्यमाणः पूजार्थ कुसुमस्रजः उच्चासनस्थ आदत्ते यष्ट्या दोष्णथवा पदा स्वामिनारायणाय स्वाहा क्वचित् स्ववीक्षा मात्रेण पुरुषान् योषितोऽपि च समाधिं कारयत्याशु ततश्चोत्थापयत्यथ स्वामिनारायणाय स्वाहा आह्वातुं स्वान्तिके कश्चित् दूरस्थं सदसि क्वचित् करोत्यसौ नेत्रसंज्ञां तर्जन्याकुंश्चनं च वा स्वामिनारायणाय स्वाहा मल्लिकादिसृजं वासौ जम्बीरादिफलं क्वचित् मन्वानः शीतलं स्वाक्ष्णोर्मुहुः स्पर्शयति प्रभुः स्वामिनारायणाय स्वाहा कृष्णस्य कीर्तनं क्वापि श्रवणं क्वापि गायनं कुर्वन् वा कारयन्नास्ते कथां ध्यानं च वा क्वचित् स्वामिनारायणाय स्वाहा कृष्णालयानि च क्वापि साधु ब्राह्मणभोजनं विधापयन् वर्तते सौ न विना सत्क्रियां क्वचित् स्वामिनारायणाय स्वाहा यद्भक्तिधर्मसम्बन्धि कार्यमारभते स्वयं शीघ्रं समापने तस्य वर्तते स्य स्वभावतः स्वामिनारायणाय स्वाहा आदावन्विश्च झटिति करेणादाय नक्तकं मुखे दधदसौ छिक्काम् आचरत्यायतध्वनि स्वामिनारायणाय स्वाहा द्विस्त्रीर्वा युगपच्चासौ छिक्का यत्येवमेव हि निष्कामभक्तविहित स्वसेवातिरुचिः प्रभुः स्वामिनारायणाय स्वाहा जृम्भमाणो हरिहरीत्येवमुच्चारयन्नसौ नयने करपद्मेन द्विस्तिर्वा मृषति क्वचित् स्वामिनारायणाय स्वाहा क्वचिन्नर्मप्रसङ्गे स्वे रतिहासविधित्सया दत्तेग्रतो मुखाब्जस्य करेण निजनक्तकं स्वामिनारायणाय स्वाहा देशान्तरात् उपायातान् सतोऽन्यांश्चात्मनः प्रियान् दृष्ट्वा सद्यो मुदोत्थाय स्वजते निर्भरं क्वचित् स्वामिनारायणाय स्वाहा क्वचित् प्रीत्या स्वभक्तस्य शीर्ष्णि दत्ते करद्वयं कस्यचिच्च स्पर्शयति हृदि स्वाङ्घ्रितलद्वयं स्वामिनारायणाय स्वाहा स्वाज्ञां सद्यो विधित्सन्तं तां वा सम्पाद्य चागतं कञ्चिद्दृष्ट्वा मुदा तस्य हृदि धत्तेऽङ्घ्रिपङ्कजे स्वामिनारायणाय स्वाहा अतिप्रीतोऽथ कस्मैचित् स्वघृतां कुसुमस्रजं ददाति शेखरं वापि क्वचित् स्वीयांशुकानि च स्वामिनारायणाय स्वाहा अत्युदारस्वभावः स्वप्रेष्ठं बहुधनं च वा दातुमिच्छति यत्तत्तु दत्ते पात्राय तत्क्षणं स्वामिनारायणाय स्वाहा करपादाङ्गुलीनां च कुरुते मोटनं क्वचित् स्वान्तिकस्थेन भक्तेन कारयत्यपि वा क्वचित् स्वामिनारायणाय स्वाहा कञ्चिदप्यार्तमालोक्य श्रुत्वा वासौ कदाचन सहसा राम रामेति वदत्यतिदयाभृतः स्वामिनारायणाय स्वाहा दुःखितं तु जनं वीक्षयं किंश्चिदपि चेतसि भृशं खिद्यं दयाद्रोऽस्मै प्रीत्योपकुरुते ह्यसौ स्वामिनारायणाय स्वाहा क्वचित् कञ्चित्ताडयन्तं दृष्ट्वा कञ्चन देहिनं अहङ्कारेणैव तं सद्यो निषेधति दयानिधिः स्वामिनारायणाय स्वाहा अपकर्ष वचः श्रुत्वा केनाप्युक्तं सतः प्रभुः भक्तस्यान्यस्य वा खिन्नस्तद्वक्तारं जुगुप्सति स्वामिनारायणाय स्वाहा क्वापि षद्गदसञ्चारे सति स्वाङ्गे स पश्यति दक्षदोर्नाडिकां सव्यकराङ्गुल्यास्तु वैद्यवत् स्वामिनारायणाय स्वाहा उत्तिष्ठति यदा गन्तुं स्वावासं सदसस्तदा जय सच्चिदानन्देति
ब्रुवान् साधुन्नमत्यसौ स्वामिनारायणाय स्वाहा उत्तिष्ठन् सदसः क्वापि ब्रूते गन्तुं निजाश्रमं सतो न मञ्चय स्वामी नारायणगिरं स च स्वामिनारायणाय स्वाहा मार्गेष्वं क्वचिदारुह्य व्रजंस्तत्कन्धरोपरि लम्बयित्वा पादमेकं तं चालयति लीलया स्वामिनारायणाय स्वाहा ललाटे तिलकं कुर्वन्निव पाण्यङ्गुलिद्वयम् ऊर्ध्वं चादः प्रणयति यदा स्वपिति तर्ह्यसौ स्वामिनारायणाय स्वाहा स्वापकाले स्वतुलसी मालामादाय पाणिना दक्षिणेन भजन् कृष्णं करोति शयनं निशि स्वामिनारायणाय स्वाहा शयनं कुरुते यर्हि तदा प्रावारवाससा न मुखं पिदधातीति वृत्तिस्तस्य स्वभावतः स्वामिनारायणाय स्वाहा शयानं गाढनिद्राणं स्पृश्येत्तं यदि कश्चन तर्हि सद्यः प्रबुध्येनं मृते कौसिति सम्भ्रमात् स्वामिनारायणाय स्वाहा एवं विदाः सन्ति हरेरनेके चेष्टा विशेषः ससुलक्षणा वै यो भावयेत्तान् हृदयेऽनुवस्त्रं तस्मै सदद्यान्निजदर्शनं हि स्वामिनारायणाय स्वाहा एवं भूतेन वासता हरिणा दुर्गपत्तने सुधातुल्यानि वाक्यानि यानि प्रोक्तानि भूरिशः स्वामिनारायणाय स्वाहा ततो ग्रामान्तरं गत्वा यानि प्रोक्तानि तेन च धर्मज्ञानविरागात्मदृढभक्तिमया निह स्वामिनारायणाय स्वाहा कतिचित्तेषु द्रुम्भयन्ते यथा मति यथा श्रुतं तदेकान्तिकभक्तानां प्रीत्ये पद्यैर्मनोरमे हि स्वामिनारायणाय स्वाहा समासतः प्रोक्तमिदं चरित्रं श्रीधर्मसूनोरिह यो मनुष्यः पठिष्यति श्रोष्यति वापि भक्त्या सलाप्स्यते वै पुरुषार्थसिद्धिं स्वामिनारायणाय स्वाहा इति श्रीहरिवाक्यसुधासिन्धौ शतानन्दविरचिते उपोद्घातप्रकरणं स्वामिनारायणाय स्वाहा वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमेर्मुदा धर्मनन्दनमहं विचिन्तये ओम श्री स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कृष्णाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री वासुदेवाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री नरनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री प्रभवे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्तिधर्मात्मजाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री जन्मने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कृष्णाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री नारायणाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री हरये नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री हरि कृष्णाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री घनश्यामाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री धार्मिकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्तिनंदनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री बृहस्पतिधराय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा शुद्धाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री राधा कृष्ण इष्ट देवताय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री मरुत्सुत प्रियाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री काले भैरवाद्यति भीषणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम जितेन्द्रियाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम चिताहाराय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री तीव्र वैराग्याय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री आस्तिकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री योगेश्वराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री योग कला प्रवृत्तये नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री धैर्यवते नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री ज्ञानिने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री परमहंसाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री तीर्थकृते नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री तीर्थिकार्चिताय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री क्षमानिधये नमः ओम श्री स्वामिनारायणाय स्वाहा ओम सदोनिद्राय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम ध्याननिष्ठाय नमः
ओम श्री स्वामिनारायणाय ओम स्वाहा श्री तपः प्रियाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सिद्धेश्वराय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा स्वतंत्राय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम ब्रह्म विद्या प्रवर्तकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री पाषण्डोच्छेदन पटवे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा स्वस्वरूपाचल स्थिते नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री प्रशांत मूर्तये नमः ओम श्री स्वामिनारायणाय ओम स्वाहा निर्दोषाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा से सुरगुरुवादि मोहनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम से तिकारुण्यनयनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा से उद्वार्ध प्रवर्तकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा महाव्रताय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा साधुशीलाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम साधु विप्र प्रपूजकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा अहिंसा यज्ञ प्रस्तोत्रे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा साकार ब्रह्म वर्णनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम स्वामी नारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम स्वामिने नमः ओम श्री स्वामिनारायणाय ओम स्वाहा कालदोष निवारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम सत्शास्त्र व्यसनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम सद्य समाधि सिद्धिकारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम कृष्णार्चा स्थापन कराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम कौलद्विषे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम कलितारकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा प्रकाश रूपाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम निर्दम्भाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम सर्वजीव हितावहाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम भक्ति संपोषकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम शिवाग्मिने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम चतुर्वर्ग फलप्रदाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम निर्मत्सराय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा भक्तवर्मणे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा बुद्धिदात्रे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सतिपावनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम अपधरते नमः ओम श्री स्वामिनारायणाय स्वाहा ओम से ब्रह्मधाम दर्शकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम से अपराजिताय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम से आसमुद्रांत सतीर्थये नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्रित संस्कृति मोचनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम उदाराय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सहजानंदाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम साध्विधर्म प्रवर्तकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम सिकंदर पदर्पदलनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम से वैष्णव क्रतुकारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम से पंचायतन सन्मानाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम से नैष्ठिक व्रत पोषकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम प्रगल्भाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा निःस्पृहाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम सत्य प्रतिज्ञाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा भक्तवत्सलाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम अरोषणाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा दीर्घदर्शिने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम षडुर्मि विजयक्षमाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम निरहंकृतये नमः ओम श्री स्वामिनारायणाय स्वाहा ओम अद्रोहाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम ऋजवे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम सर्वोपकारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम नियामकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा उपशम स्थिते नमः ओम श्री स्वामिनारायणाय ओम स्वाहा विनेवते नमः ओम श्री स्वामिनारायणाय स्वाहा ओम गुरुवे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम अजातवेरिणे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम निर्लोभाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम महापुरुषाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम से आत्मदाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम से अखंडितार्ष मर्यादाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम से व्यास सिद्धांत बोधकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम मनोनिग्रह युक्तिज्ञाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम से यमदूत विमोचकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम पूर्णकामाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सत्यवादिने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम गुणग्राहिणे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा तस्मयाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम सदाचार प्रियतराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम पुण्य श्रवण कीर्तनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम सर्वमंगल सद्रूप नाना गुण विचेष्टिताय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा इति श्री जनमंगल नामावली समाप्ता।
जय सद्गुरु स्वामी प्रभु जय सद्गुरु स्वामी सहजानंद दयाळु सहजानंद दयाळु बलवंत बहुनामी प्रभु जय सद्गुरु स्वामी चरण सरोज तमारा वंदु कर जोड़ी प्रभु वंदु कर जोड़ी चरणे शीश धराथी चरणे शीश धराथी दुख नाख्या तोड़ी प्रभु जय सद्गुरु स्वामी नारायण नर भ्राता द्विज कुल तनुधारी प्रभु द्विज कुल तनुधारी पामर पतित उधार्या पामर पतित उधार्या अगणित नर नारी प्रभु जय सद्गुरु स्वामी नित्य नित्य नौतम लीला करताय विनाशी प्रभु करताय विनाशी 68 तीरथ चरणे 68 तीरथ चरणे कोटि गया काशी प्रभु जय सद्गुरु स्वामी पुरुषोत्तम प्रगटनु जे दर्शन करशे प्रभु जे दर्शन करशे काळ कर्म थी छोटी काळ कर्म थी छोटी कुटुंब सहित तरशे प्रभु जय सद्गुरु स्वामी आय अवसर करुणा निधि करुणा बहु कीधी वाले करुणा बहु कीधी मुक्तानंद कहे मुक्ति मुक्तानंद कहे मुक्ति सुगम करी सीधी प्रभु जय सद्गुरु स्वामी जय सद्गुरु स्वामी प्रभु जय सद्गुरु स्वामी सहजानंद दयाळु सहजानंद दयाळु बलवंत बहुनामी प्रभु जय सद्गुरु स्वामी बोलो स्वामी नारायण भगवान की जय। अगर ये वीडियो आपको पसंद आया हो तो लाइक करें और शेयर करना मत भूलिए। सब्सक्राइब करें सरदार कथा चैनल को और बेल आइकॉन पर क्लिक करना मत भूलिए लेटेस्ट वीडियो सबसे पहले पाने के लिए।